श्री सरस्वती स्तोत्रम्। शुक्लां ब्रह्म विचारसार परमा माद्यां जगद्व्यापिनीं वीणा पुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधते पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगणेन्द्रसमानयुतं तव नौमि सरस्वतीपादयुगम्। शशिशुद्धसुधाहिमधामयुतं शरदम्बरबिम्बसमानकरम् बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वतीपादयुगम्। कनकाब्जविभूषितभूतिभावं भवभावविभासितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वतीपादयुगम्। भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वतीपादयुगम्। मतिहीनजनाश्रयपादमिदं सकलागमभासितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वतीपादयुगम्। परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वतीपादयुगम्। सुरमौलिमणिद्योतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलेपितचन्द्रशिवं
तव नौमि सरस्वतीपादयुगम् गुणनैककुलस्थितिभीतिपदं गुणगौरवगर्वितसत्यपदम् कमलोदरकोमलपादतलं तव नौमि सरस्वतीपादयुगम् तव नौमि सरस्वतीपादयुगम् त्रिसन्ध्यं यो जपेन्नित्यं जले वापि स्थले स्थितः पाठमात्राद्भवेत् प्राज्ञो ब्रह्मनिष्ठः पुनः पुनः शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधते पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगणेन्द्रसमानयुतं तव नौमि सरस्वतीपादयुगम् शशिशुद्धसुधाहिमधामयुतं शरदम्बरबिम्बसमानकरम् बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वतीपादयुगम् कनकाब्जविभूषितभूतिभावम् भवभावविभासितभिन्नपदम् प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वतीपादयुगम् भवसागरमार्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वतीपादयुगम् मतिहीनजनाश्रयपादमिदं सकलागमभासितभिन्नपदम् परिपूरितविश्वमनेकभावं तव नौमि सरस्वतीपादयुगम्
परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वतीपादयुगम् सुरमौलिमणिद्योतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलेपितचन्द्रशिवं तव नौमि सरस्वतीपादयुगम् गुणनैककुलस्थितिभीतिपदं गुणगौरवगर्वितसत्यपदम् कमलोदरकोमलपादतलं तव नौमि सरस्वतीपादयुगम् तव नौमि सरस्वतीपादयुगम् त्रिसन्ध्यं यो जपेन्नित्यं जले वापि स्थले स्थितः पाठमात्राद्भवेत् प्राज्ञो ब्रह्मनिष्ठः पुनः पुनः शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगणेन्द्रसमानयुतं तव नौमि सरस्वतीपादयुगम् शशिशुद्धसुधाहिमधामयुतं शरदम्बरबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वतीपादयुगम् कनकाब्जविभूषितभूतिभवं भवभावविभासितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वतीपादयुगम् भवसागरमार्जनभीतिनुतं
प्रतिपादित सन्ततिकारमिदम् विमलादिकसुत्तविशुद्धपदं तव नौमि सरस्वतीपादयुगम् मतिहीन जनाश्रयपादमिदं सकलागमभासितभिन्नपदम् परिपूरितविश्वमनेकभवम् तव नौमि सरस्वतीपादयुगम् परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वतीपादयुगम् सुरमौलिमणिद्योतिशुभ्रकरं विषयादिमहाभयवर्णहरम् निजकान्तिविलेपितचन्द्रशिवं तव नौमि सरस्वतीपादयुगम् गुणनैककुलस्थितिभीतिपदं गुणगौरवगर्वितसत्यपदम् कमलोदरकोमलपादतलं तव नौमि सरस्वतीपादयुगम् तव नौमि सरस्वतीपादयुगम् त्रिसन्ध्यं यो जपेन्नित्यं जले वापि स्थले स्थितः पाठमात्राद्भवेत् प्राज्ञो ब्रह्मनिष्ठः पुनः पुनः शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगणेन्द्रसमानयुतं तव नौमि सरस्वतीपादयुगम् शशिशुद्धसुधाहिमधामयुतं शरदम्बरबिम्बसमानकरम्
बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वतीपादयुगम् कनकाब्जविभूषितभूतिभवम् भवभावविभासितभिन्नपदम् प्रभुचित्तसमाहितसाधुपदम् तव नौमि सरस्वतीपादयुगम् भवसागरमार्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदम् विमलादिकशुद्धविशुद्धपदम् तव नौमि सरस्वतीपादयुगम् मतिहीनजनाश्रयपादमिदं सकलागमभासितभिन्नपदम् परिपूरितविश्वमनेकभवम् तव नौमि सरस्वतीपादयुगम् परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वतीपादयुगम् सुरमौलिमणिद्योतिशुभ्रकरं विषयादिमहाभयवर्णहरम् निजकान्तिविलेपितचन्द्रशिवं तव नौमि सरस्वतीपादयुगम् गुणनैककुलस्थितिभीतिपदं गुणगौरवगर्वितसत्यपदम् कमलोदरकोमलपादतलं तव नौमि सरस्वतीपादयुगम् तव नौमि सरस्वतीपादयुगम् त्रिसन्ध्यं यो जपेन्नित्यं जले वापि स्थले स्थितः पाठमात्राद्भवेत् प्राज्ञो ब्रह्मनिष्ठः पुनः पुनः शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधते पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं
बुद्धिप्रदां शारदाम् रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगणेन्द्रसमानयुतं तव नौमि सरस्वतीपादयुगम् शशिशुद्धसुधाहिमधामयुतं शरदम्बरबिम्बसमानकरम् बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वतीपादयुगम् कनकाब्जविभूषितभूतिभवम् भवभावविभासितभिन्नपदम् प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वतीपादयुगम् भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदम् विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वतीपादयुगम् मतिहीनजनाश्रयपादमिदं सकलागमभासितभिन्नपदम् परिपूरितविश्वमनेकभवम् तव नौमि सरस्वतीपादयुगम् परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वतीपादयुगम् सुरमौलिमणिद्योतिशुभ्रकरं विषयादिमहाभयवर्णहरम् निजकान्तिविलेपितचन्द्रशिवं तव नौमि सरस्वतीपादयुगम् गुणनैककुलस्थितिभीतिपदं गुणगौरवगर्वितसत्यपदम् कमलोदरकोमलपादतलं तव नौमि सरस्वतीपादयुगम् तव नौमि सरस्वतीपादयुगम् त्रिसन्ध्यं यो जपेन्नित्यं जले वापि स्थले स्थितः पाठमात्राद् भवेत् प्राज्ञो
ब्रह्मनिष्ठः पुनः पुनः शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधते पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगणेन्द्रसमानयुतं तव नौमि सरस्वतीपादयुगं शशिशुद्धसुधाहिमधामयुतं शरदम्बरबिम्बसमानकरम् बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वतीपादयुगं कनकाब्जविभूषितभूतिभावम् भवभावविभासितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वतीपादयुगम् भवसागरमाज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वतीपादयुगं मतिहीनजनाश्रयपादमिदं सकलागमभासितभिन्नपदम् परिपूरितविश्वमनेकभवं तव नौमि सरस्वतीपादयुगं परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वतीपादयुगम् सुरमौलिमणिद्योतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलेपितचन्द्रशिवं
तव नौमि सरस्वतीपादयुगम् गुणनैककुलस्थितिभीतिपदम् गुणगौरवगर्वितसत्यपदम् कमलोदरकोमलपादतलं तव नौमि सरस्वतीपादयुगम् तव नौमि सरस्वतीपादयुगम् त्रिसन्ध्यं यो जपेन्नित्यं जले वापि स्थले स्थितः पाठमात्राद्भवेत् प्राज्ञो ब्रह्मनिष्ठः पुनः पुनः शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधते पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगणेन्द्रसमानयुतं तव नौमि सरस्वतीपादयुगम् शशिशुद्धसुधाहिमधामयुतं शरदम्बरबिम्बसमानकरम् बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वतीपादयुगम् कनकाब्जविभूषितभूतिभावम् भवभावविभासितभिन्नपदम् प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वतीपादयुगम् भवसागरमाज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वतीपादयुगम् मतिहीनजनाश्रयपादमिदं सकलागमभासितभिन्नपदम् परिपूरितविश्वमनेकभवम् तव नौमि सरस्वतीपादयुगम्
परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वतीपादयुगम् सुरमौलिमणिद्योतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलेपितचन्द्रशिवं तव नौमि सरस्वतीपादयुगम् गुणनैककुलस्थितिभीतिपदं गुणगौरवगर्वितसत्यपदम् कमलोदरकोमलपादतलं तव नौमि सरस्वतीपादयुगम् तव नौमि सरस्वतीपादयुगम् त्रिसन्ध्यं यो जपेन्नित्यं जले वापि स्थले स्थितः पाठमात्राद्भवेत् प्राज्ञो ब्रह्मनिष्ठः पुनः पुनः शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगणेन्द्रसमानयुतं तव नौमि सरस्वतीपादयुगम् शशिशुद्धसुधाहिमधामयुतं शरदम्बरबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वतीपादयुगम् कनकाब्जविभूषितभूतिभावं भवभावविभासितभिन्नपदम् प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वतीपादयुगम् भवसागरमार्जनभीतिनुतं
प्रतिपादित सन्ततिकारमिदम् विमलादिकसुत्तविशुद्धपदम् तव नौमि सरस्वतीपादयुगम् मतिः न जनाश्रयपादमिदं सकलागमभासितभिन्नपदम् परिपूरितविश्वमनेकभवम् तव नौमि सरस्वतीपादयुगम् परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वतीपादयुगम् सुरमौलिमणिद्योतिशुभ्रकरं विषयादिमहाभयवर्णहरम् निजकान्तिविलेपितचन्द्रशिवं तव नौमि सरस्वतीपादयुगम् गुणनैककुलस्थितिभीतिपदं गुणगौरवगर्वितसत्यपदम् कमलोदरकोमलपादतलं तव नौमि सरस्वतीपादयुगम् तव नौमि सरस्वतीपादयुगम् त्रिसन्ध्यं यो जपेन्नित्यं जले वापि स्थले स्थितः पाठमात्राद्भवेत् प्राज्ञो ब्रह्मनिष्ठः पुनः पुनः शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधते पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगणेन्द्रसमानयुतं तव नौमि सरस्वतीपादयुगम् शशिशुद्धसुधाहिमधामयुतं शरदम्बरबिम्बसमानकरम्
बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वतीपादयुगम् कनकाब्जविभूषितभूतिभावं भवभावविभासितभिन्नपदम् प्रभुचित्तसमाहितसाधुपदम् तव नौमि सरस्वतीपादयुगम् भवसागरमार्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदम् विमलादिकसुत्तविशुद्धपदं तव नौमि सरस्वतीपादयुगम् मतिहीनजनाश्रयपादमिदं सकलागमभासितभिन्नपदम् परिपूरितविश्वमनेकभवं तव नौमि सरस्वतीपादयुगम् परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वतीपादयुगम् सुरमौलिमणिद्योतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलेपितचन्द्रशिवं तव नौमि सरस्वतीपादयुगम् गुणनैककुलस्थितिभीतिपदं गुणगौरवगर्वितसत्यपदम् कमलोदरकोमलपादतलं तव नौमि सरस्वतीपादयुगम् तव नौमि सरस्वतीपादयुगम् त्रिसन्ध्यं यो जपेन्नित्यं जले वापि स्थले स्थितः पाठमात्राद्भवेत् प्राज्ञो ब्रह्मनिष्ठः पुनः पुनः शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं
बुद्धिप्रदां शारदां रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगणेन्द्रसमानयुतं तव नौमि सरस्वतीपादयुगम् शशिशुद्धसुधाहिमधामयुतं शरदम्बरबिम्बसमानकरम् बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वतीपादयुगम् कनकाब्जविभूषितभूतिभवम् भवभावविभासितभिन्नपदम् प्रभुचित्तसमाहितसाधुपदम् तव नौमि सरस्वतीपादयुगम् भवसागरमार्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदम् विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वतीपादयुगम् मतिहीनजनाश्रयपादमिदं सकलागमभासितभिन्नपदम् परिपूरितविश्वमनेकभवम् तव नौमि सरस्वतीपादयुगम् परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वतीपादयुगम् सुरमौलिमणिद्योतिशुभ्रकरं विषयादिमहाभयवर्णहरम् निजकान्तिविलेपितचन्द्रशिवं तव नौमि सरस्वतीपादयुगम् गुणनैककुलस्थितिभीतिपदं गुणगौरवगर्वितसत्यपदम् कमलोदरकोमलपादतलं तव नौमि सरस्वतीपादयुगम् तव नौमि सरस्वतीपादयुगम् त्रिसन्ध्यं यो जपेन्नित्यं जले वापि स्थले स्थितः पाठमात्राद् भवेत् प्राज्ञो
ब्रह्मनिष्ठः पुनः पुनः शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधते पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगणेन्द्रसमानयुतं तव नौमि सरस्वतीपादयुगं शशिशुद्धसुधाहिमधामयुतं शरदम्बरबिम्बसमानकरम् बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वतीपादयुगं कनकाब्जविभूषितभूतिभवम् भवभावविभासितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वतीपादयुगम् भवसागरमार्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वतीपादयुगम् मतिहीनजनाश्रयपादमिदं सकलागमभासितभिन्नपदम् परिपूरितविश्वमनेकभवं तव नौमि सरस्वतीपादयुगम् परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वतीपादयुगम् सुरमौलिमणिद्योतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलेपितचन्द्रशिवं
तव नौमि सरस्वती पादयुगम् गुणनैककुलस्थितिभीतिपदं गुणगौरवगर्वितसत्यपदम् कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगम् तव नौमि सरस्वती पादयुगम् त्रिसन्ध्यं यो जपेन्नित्यं जले वापि स्थले स्थितः पाठमात्राद्भवेत् प्राज्ञो ब्रह्मनिष्ठः पुनः पुनः। श्री सरस्वत्यार्पणमस्तु। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय माँ सरस्वती।